हरि ओम मा स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विषभवेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीकुपयो दिव्यान्तरिक्षे पयोधाः पयसवतीः प्रदिशः सन्तु मज्जं वा विष्णोरराटमसि विष्णोः स्रत्रेस्थो विष्णोः स्योरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवीत्वा अग्निर्देवता भातो देवता सूर्यो देवता चंद्रमा देवता बसवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवेनाधिभवे भवः समां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्य सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणो द्विपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नाम शिशवादितिस्ते पीता नामस्ते अस्तु माम हृग्गोसीः निवर्तयाम्यायुगेन्नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्त्वा यसुवीर्जाय विश्वानि देवसवितर्दुरिता निपरासुव जद्भद्रन्तन्न आसुव द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वेर्देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदान गुरसो यत्साम सर्वेखामे वैनामे तद्वेदान गुरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु।